सर्वतोमुखः अग्निः अभ्यक्षरमन्त्रस्य कौशमविपाख्यऋषेः पृष्ठवगाय अग्निपूजाकर्मणि विनियोगः अवमुष्टाहुतया नमः गौ तदनाभ्यस्व श्री श्री स्वाहा यो मध्यमशिखाय कौशल अनामिका कवचाभ्यां नमः कनिष्ठ नमः पत्रकरपृष्ठाभ्या वस्त्राय पट हे वैश्वानरगन्धचन्दनं कस्तूरी मोदाङ्कितम् सिद्धाब्जासनकुन्द भैरवारवा माला मल्लिका आदिभि गुगुल्यादि वनस्पति रसपूतः कर्पूर मोदाङ्कित नैवेद्यन्ते निवेदयामि गोगुरु गुर्णन्तु मां सादरे। दधिचि गोत्र घृतकल्लोलः प्रवर वरदनामाग्रे नमः। वरदनामाग्रे आवाहयामि त्रायच्छ आवाहन तस्तापन सन्निधान संयोधन सगण वगुन्धन धेनु मुद्रामृतिगण महामुद्रा परिमिकर्णानि दर्शते। वरदनामाग्रे आद्यास नमः, पादे पादास नमः, आद्य अर्घ्य स्वाहा, आद्य गन्धो नमः, आद्येन पुष्पाणि भोगान्, आद्येन धूपः स्वाहा, आद्येन दीपः स्वाहा, दीपनि पञ्चे आचमनीयकं स्वाहा। नैवेद्य नमः। ହଁ, ଦେଇଦିଅ, କଣ ଦେଇଦିଅ, କଣ ହବ? नैवेद्य नमः। नैवेद्यन्ते घृत आचमनी स्वधा। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। अमृत विधानमधिताम्बुलान्ते आचमनी स्वधा। पुष्पाञ्जलि। हे सर्व फुल्बे, हे सर्वभक्ष्य उत्तव दहने सुख्यात श्री सप्त जुहा शुच शोभित दक्ष भागे वामे सुपात्र व्यजन हृत वह्नि देव नैमित वाङ्घ्रिकमले कुसुमाञ्जलिना वरदनामाग्ने पूजाङ्ग पुष्पाञ्जलि समर्पयामि। सन्तुष्टः वरदो वा अग्निं प्रगत वन्दे जात वेद हुतासन सुवर्ण वर्ण मङ्गलं धान्तारो विश्वतमुखः। प्रार्थना पूर्वक नमस्कार करोमि। ॐ प्रजापतये स्वाहा, प्रजापतये इन्द्राय स्वाहा, इन्द्राय अग्नये स्वाहा, सोमाय स्वाहा, सोमपूर्वाधे पुण्याभासन विष्णु पुण्याः राज्य प्रदान कृष्णान्तोगत्र भूतपर्ण रुद्रपदन्त्रगत कन्नो सस्यान चितरत्न देव सरमण सपत्रेकाय अनुसदेविना तस्य पुत्र धनुसूर्य प्राप्त काम लोकाष्टपाषाण मृत्तिका निर्मित नौद नूतन सौध प्रवेश प्रतिष्ठा होम कर्मारंभ क्रियदावार ग्रहण क्षेत्र अमृत जोगेस्तु सर्वे नवग्रह परिपूर्णम छिद्रमस्तु। शुभं भवतु, शुभं भवतु, सर्व शुभं भवतु। ॐ भू स्वाहा अग्नये, भुव स्वाहा वायवे, स्व स्वाहा सूर्याय, भूर्भुव स्व स्वाहा अग्निवायु त्वन्ने अग्नि वनुष विद्वादेवस्यालावयाशिषिता तदिष्टा वह्नि तमसुचानो विश्वादशाङ्गुषे स्वाहा। अग्नि मम भवति न ज्येष्ठस्य उषविष्टवयकृन्न वरुणो रराणो प्रियमृगमो वन स्वाहा। अग्निशनभिषस्ति वाचत्वामितो मया वशे वारञ्जज्ञ भवासये न दैव स्वाहा। यत सत्त्वं वर्णजिज्ञापासवृतामहन्तो देविन्वद्वर विष्णु विश्वे मुञ्चन्तु मरुत। उदुतम वर्णपा समस्वं तमाधव वथ तमाश्यामा वैश्वानरजात वेद इहावह लोहिताख्य सर्वकर्मणि साधय स्वाहा। वरदनामा तदेवाग्नि सदादित्य तद्वायुस्तन्द्रमा तदन सुगत ब्रह्म तत्प्रजापति स्वाहा। वरदनामा चित्पिङ्गल हन हन दह दह वच वच मथ मथ सर्वयं वय स्वाहा। ॐ अन्तरिक्षाय स्वाहा स्वाहा प्रत्यदेवताय स्वाहा प्रत्यवत्ताय कान्दात् कान्दात् परवन्ति पुरुष पुरुष स्मरिवान्द्रे प्रत्ययनु सहस्रन् हतेन च स्वाहा। राहोवे सायदेवताय स्वाहा प्रत्यदेवताय स्वाहा प्रत्यय। ॐ केतु गुणवान् केतु केतमर्थे अपससे समुद्रा स्वाहा। इदं च केतु सायदेवताय स्वाहा प्रत्यदेवताय स्वाहा प्रव्याज्ञपग्रैव सन्तुष्ट वरदो भव। गं गणपतये स्वाहा, दुर्गायै स्वाहा, वायव्ये स्वाहा, आकाशाय स्वाहा। अश्विनी कुमाराभ्य पञ्चलोकपालेभ्य सन्तुष्ट वरदो भव। ॐ विष्णुत्यादेवं पूर्वकर्ता पुण्याहं शुभ पूर्ण कृष्णान्तगत्र। चतुर्वेदान्तर्गत कन्नो शाखा दशाध्यायन हिदन्ते चित्रदेव सर्वण सप्तकाय इदन्ते अनुसारे विना तस्य पुत्र पौत्र नूतन शब्द प्रवेश प्रतिष्ठा मकर पूर्णाहुति पूर्णाहुति अवने विनियोग। ओम नमो भगवते बलभद्रदेवाय स्वाहा। ह्रीं सुभद्रा देवी ह्रीं जगन्नाथ देवाय स्वाहा। सुदर्शन चक्राय स्वाहा। मदन मोहन देवाय स्वाहा। राधा मोहन देवाय राधाकांत देवाय गोपीनाथ देवाय स्वाहा। दधिवापन देवाय स्वाहा। श्रीक्षेत्र विमला देवी स्वाहा। भट्ट गणेश्वराय स्वाहा। भोर्ग वैशिवपथाय स्वाहा। महालक्ष्मी देवी स्वाहा। रघुनाथ देवाय स्वाहा। नमो भगवते अंजनेयाय महाबलाय स्वाहा। हनुमते सत्यनारायणाय स्वाहा। सत्यदेवाय स्वाहा। संतान गोपालाय स्वाहा। नमः शिवास्लिंगराज देवाय स्वाहा। कपिलेश्वर देवाय स्वाहा। भवलेश्वर देवाय स्वाहा। लोकेश्वर देवाय स्वाहा। नीलकंठेश्वर देवाय स्वाहा। वैद्यनाथ देवाय स्वाहा। सोमनाथ देवाय स्वाहा। लोकनाथ देवाय स्वाहा। सिंहनाथ देवाय स्वाहा। काशी विश्वनाथ देवाय स्वाहा। लंकेश्वर देवाय स्वाहा। पंचलिंगेश्वर देवाय स्वाहा। अष्ट शंभु द्वादश ज्योतिर्लिंगेभ्य एकासुर हटकेश्वर देवाय पार्वती देवी स्वाहा। ओ ह्रीं मंगला देवी स्वाहा। बघे देवी स्वाहा। करी बघे देवी स्वाहा। गण बघे देवी स्वाहा। काली देवी स्वाहा। संतोषी देवी स्वाहा। खंडुआला देवी स्वाहा। महिषासुरी देवी स्वाहा। जागुले देवी स्वाहा। हिंगुले देवी स्वाहा। चर्चिकाही देवी स्वाहा। विरजाही देवी स्वाहा। समलाही देवी स्वाहा। शंकर शारदा देवी स्वाहा। काकतपुरु मंगला देवी बाणपुरु भगवती देवी उग्रतारा देवी कालिजाई देवी दक्षिण कालिकाई दश महाविद्या योगिनी गणेभ्य कात्यायनी गणेभ्य सर्वेभ्य देवीभ्य स्वाहा। सर्वा देवा देवीभ्य स्वाहा। अग्नये स्वाहा। अग्नये श्रेष्ठ पुरुषये स्वाहा। ओम प्रधान देव वरता पृथिव्याः कवि सम्रातामतिथि च नानाः नासन्न पात्र जनयन्ति देवा स्वाहा। पुण्ये ओम पुनस्त्वाहा दित्या रुद्राः वसभा समिन्धता पुनर्ब्राह्मणो वसमानस्य कामा स्वाहा। पूर्णे पौषः पूर्णादर्भी परापत्ता सुपूर्णे पुनरापत्ता विप्रणामः स्वाहा। पूर्णे पौषः ओ इदन्ते स्वाहाई स्वाहा स्वाहाई स्वधाई स्वाहा स्वधाई दक्षिणाई स्वाहा दक्षिणाई गुरवे नमः गुरवे परम गुरवे नमः परम गुरवे परापर गुरवे नमः परापर गुरवे परमेष्ट परमेष्ट गुरवे दिव्य दिव्य गुरवे मानस गुरवे नमः सिद्ध गुरवे नमः सिद्ध गुरवे। ये चित्तरे हाँ और से फायदा नहीं जुआ हाँ धान हाँ दीप ओळी समस्त पळाई शकतो। हाँ हम वही के धर्म ये पास सिलवा और पुनः ये समस्त स्वाहा। ଆଉ କଣ ଦୀପ ଧାନ ତ ଅଛି ଧାନ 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 ଟିକେ ଆଉ ଗଲା ଆଉ କଣ ଆଉ ଗୋଟେ ପକେଇଦବା ପଡ଼ିଯାଇଥିବ। ଧାନ ଗଲା ଧାନ ଗଲା ଧାନ ଧାନ ଗଲା ଆଉ କିଛି ନାହିଁ ଧାନ ଗଲା ଚନ୍ଦନ ଗଲା ଫୁଲ ଗଲା ଆଉ ଗୋବର ଟିକେ ଦେଇଦେଲେ କମିଯିବ। 500 ବୁଣିଦେବି। ହଁ ଦେଖେ ଘରେ ପକେଇ ଦେଉଛୁ ମାରିବ। आपस्तमर्भुवः नो मृगणाय चक्षुषा तस्य वाजते हनोः सहस्रमातरः तस्मा आरङ्गमादीपः तस्य ख्याह्यति निमथौ आपजन यथा सनः स्थानुर्जं धातु नो मृगणाय चक्षुषा चक्षुषीव तमो रसः तस्य वाजते हनः औसः इदमातर तस्मारुङ्मातस्य ख्याय निर्मत आपचन्न यथात्सनः। ପାଟଣ ସବୁ ପଳେଇ ଆସିଲେଣି। ପାଟଣ ସବୁ ପଳେଇ ଆସିଲେଣି। କିଏ ସେ? ଏ ଖୁଡ଼ି ସାନ ଖୁଡ଼ି ଟଗର ସାନ ଖୁଡ଼ି ବଡ଼ ଖୁଡ଼ି ସବୁ ଆସିଲେଣି। ଆସ ଆସ, କାଲି ଉଣେଇ ଦେଲେ ଯିବ। ମୋର ଭଲ ପକେଇଦ, ଆସ। ଗୋଟଟା ନେଇଯା, ଗୋଟା ଲଗେଇଦେବ। ଆସ। ଇଏ ବହି ଧରିକି ନୁହଁ, ଆମ ସିନ୍ଦୁରେ। ବହି ସେ ଲୋକ ବହି ଦେଇଦିଅ। ବହି।